शरणं गुरुं परं श्रीचरणं वेद विद्यानंदगिरिं शरणं वेद विद्यानंदगिरिं शरणं। अश्विनायज्वरीरिषोद्रवत्पाणीषु बृहस्पति पुरुभुजच नश्यतम् अश्विना पुरुदं ससानराशवीरया धिया धिष्ण्यावनतं गिराः दस्रा युवाकवस्सुताना सत्य वृक्तबर्हिषः आयतं रुद्रवर्तनी इन्द्रायाहि चित्रभानो सुता इमे त्वायवाः अण्वीभिस्तना पूता साः इन्द्रायाहि धियेषितो विप्रजूत सुतावतः उपब्रह्माणि वाघताः इन्द्रायाहि तूतु जानवुपब्रह्माणि हरिवः सुते दधिष्वनश्च नाः ओमासश्चर्षणि धृतो विश्वे देवो स आगत दाश्वांसो दाशुषस्सुतम् विश्वे देवासो अप्तुरस्सुतमागन्ततूर्णयः उस्रा इव स्वसराणि विश्वे देवासो अश्रिध एहि मायासो अद्रुहाः मेधं जुषन्तवह्नयः पावका नः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टु धिया वसुः चोदयित्री सोनृतानाञ्चेतन्ती सुमतीनां यज्ञं दध्ये सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति। ॐ सुरूपकृत्रुमूतये सुदुघामिव गोदुहे जुहोम सिद्ध्य विद्यवी उपनस्सवनागहि सोमस्य सोमपापिबा गोदा इद्रेवतो मदाह अथाते अन्तमानां विद्यामसुमतीनां मानो अतिख्य आगहि परे हि विग्रमस्त्रुतमिन्द्रं पृच्छावि पश्चिदं यस्ते सखिभ्य आवरम् उत ब्रुवन्तु नो निदो निरन्यतश्चिदारत दधाना इन्द्र इद्दुवाः उत नः सुभगां अरिर्वोचेयुर्दस्म कृष्टयाः श्यामेन्द्रस्य शर्मणि एमाशु माशवे भरयज्ञश्रियं नृवादनं पतयन्नन्दयत्सखम् अस्य पीत्वा शतक्रतो घनो वृत्राणामभवः प्रावो वाजेषु वाजिनम् तन्त्वा वाजेषु वाजिनं वाजयामशतक्रतो धनानामिन्द्रसातये यो रायो ओवनिर्महात्सुपारस्सुन्
नृतः सखा तस्मा इन्द्राय गायत। ॐ आत्वेतानिषीदतेन्द्रमभिप्रगायत सखायस्तोमवहसः पुरुतमं पुरूणामीश नम्बर्याणाम् इन्द्रं सोमे स च सुते सघनो योग अभुवत्सराय सपुरन्ध्यम् गमद्वाजेभिरासनः यस्य संस्थेन वृण्वते हरी समत्सु शत्रवः तस्मा इन्द्राय गायत सुतपाव्रे सुता इमे शुच योयन्ति वीतये सोमासो दध्याशिरः त्वं सुतस्य पीतये सद्यो वृद्धो अजायथ इन्द्रज्येष्ठ्याय सुक्रतो आत्वा विशन्त्वाशवः सोमा स इन्द्रगिर्वणः शन्ते सन्तप्रचेतसे त्वां स्तोमा अविवृधन्त्वा मुक्था शतक्रतो त्वां वर्धन्तो नो गिराः अक्षितो तिस्सनेधिमं वाजमिन्द्र सहस्रिणम् यस्मिन् विश्वानि पुंस्य मानो मर्त अभिद्रुहन्तनो नामिन्द्रगिर्वणः ईशानो यवयावधम्